द्रकाळ्यै नमः श्रीमहाकालीस्तोत्रं ध्यानम् सवारुढां महाभीमां घोरदंष्ट्रां वरप्रदा हास्ययुक्तां त्रिनेत्रां च कपालकर्त्रिकाकराम् मुक्तकेशीं ललज्जिह्वां पिबन्दीं रुदिरं मुहुः चतुर्बाहुयुतां देवीं वराभयकरां स्मरे सवारूढां महाभीमां खोरदंष्ट्रां हसन्मुखी चतुर्भुजां खड्गमुण्डवराभयकरां शिवाम् मुण्ढमालाधरां देवीं ललज्जिह्वां दिगम्बराम् एवं सञ्चितये काळीं श्मशनालयवासिनी स्तोत्रम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसप्रभा त्वं स्वाहा त्वं स्वधा त्वं हि वषत्कारसर्वात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिकास्तिदा अर्थमात्रास्तिदा नित्या यानुच्चार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैदद्धार्यते विश्वं त्वयैदत्सृज्यते जगत् त्वयैदत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा रूपां ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महा महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिमोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तदा पुष्टिस्तधा तुष्टिस्त्वं शान्ति शान्दिरे वच खड्गिनी शूलिनी खोरा गदिनी चक्रिणी तधा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्तुतिसुन्दरी परा, परा परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तुयसे तदा यया त्वया जगत्स्रष्टा यो जग सोऽपि निद्रावशं नीतकस्त्वां स्तोदुमिहेश्वर विष्णुशरीरग्रहणमहमीशानये च कारितास्ते यदोतस्त्वां क स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारिर्देवि संस्तुत मोहयत्यौ दुरादर्शावसुरौ मधुकैढभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हं तुमेतौ महासुरौ इति श्रीमहाकालीस्तोत्रम्